ओम नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयात् इतरतश्चत्तेष विज्ञास्वरात् तेने ब्रह्महृदया आदिकवये मुह्यन्ति यत्सूरया तेजो वारिमृदां यदा विनिमयो यत्र त्रिसर्गो मृषा दाना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि धर्मप्रोजितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवतं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा पररीश्वर सद्यो हृद्धवरुध्यते यत्र गतिभिः शुश्रूषिभिक्षच्छना निगमकल्पतरुगलितं फलम् सुगमुखादमृतद्रवसंयुधम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः प्रायेण अल्पायुषु सभ्या कलोऽस्मिन् युगे जना मन्दमदयो मन्दभाग्या हि वदतः आपन्नसंश्रुतिं घोरां यन्नाम विवशो गृणन् तदा सद्यो मिच्छेता यद्वेदि स्वयं भयम् यस्वानुभावमखिल श्रुतिसारमेकम् अध्यात्मदीपमतितितिर्षतां तमोन्दम् अध्यात्मदीपम् अतितितिर्षतां तमोन्दम् संसारिणां करुणयाः पुराणगुह्यम् तं व्यासोऽनुपयामि गुरुं मुनीनां सवै पुंसाम्बरो धर्मो यदो भक्तिरदोक्षजे अगैतिकीय प्रतिहता आत्मा सुप्रसीदति वासुदेवे भगवती भक्तियोः प्रयोजिता जनयति आशुवैराग्यम् ज्ञानं च यतकैतुकम् धर्मस्वनस्सिता पुंसा विश्वक्षेण गदाश्रया न उत्पादयेत् रतिम् समयेव हि केवलम् धर्मसहितापवर्गस्य नार्थोऽर्थायोपकल्पते नार्थस्य धर्मैकान्तस्य कामोलाभाहि स्मृतः कामैशनेन्द्रप्रीते लाभो जीवेत यावथा जीव
जीवस्य तत्त्वजिज्ञासा नातो यस्येह कर्मभिः वदति तत्तत्त्वविदस्तत्त्वम् यज्ञानमद्वयम् ब्रह्मेति परमात्मेति भगवानिति सज्जते तत्सददानमुनयो ज्ञानवैरागयुक्तया पश्यन्त्यात्मनिशात्माना भक्तया श्रोतगीतया अथामुम्बेदमया श्वेषा वर्णाश्रमविभागशः स्वसिस्तस्य धर्मस्य संसिद्धिर्हरितोषणम् तस्मादेकेन मनसा भगवान् पतिः श्रोतव्यचीतितव्यश्च श्रेया पूज्यश नित्यधा यत्मनुध्याशिनयुक्ताः कर्मग्रन्थिनिबन्धम् चिन्तन्ति गोविदास्तस्य पूर्णा कुर्याकटारथिम् शुश्रूषोषददानस्य वासुदेवकदारुषिः स्यान्मदत्सेवया विप्रा पुण्यतीर्थनिसेवना श्रीमतां स्वगता कृष्णा पुण्यश्रवणकीर्तना तदन्तस्तो हि अभद्राणि विदुनोतीषु गृत्सताम् नष्टप्रायेषु भद्रेषु नित्यं बाहवदः सेवया भगवति उत्तमश्लोके भक्तिर्भवति नैष्टुकी तदा रजस्तमो भावा कामलोपादयश्च ये सेदयेतैर्नाविद्धम् चिदं सत्ते प्रसीदति एवं प्रसन्नमनसो भगवद्भक्तियोगधा भगवत्तत्त्वविज्ञानम् मुक्तसङ्गस्य जायते हरे कृष्णा कृष्ण कृष्ण हरे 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 राम